व्रजेश्वरः शौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः निपिष्टनिःशेषतरुं निरीक्ष्य कञ्चित्पदार्थं शरणं गतस्त्वां निशम्य गोपीवचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्दाः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेतकुटारकृतं त्वत्पीतपूतस्तनतश्शरीरात् समुश्चलन्नुश्चतरो हि धूमः शङ्कामदादागरवः किमेषः किं चान्दनो गौलगुलवोत वेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद् भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यस्त्वं पूतनामातनुताः सुगन्धिं चित्रं पिशाच्यानहतः कुमारश्चित्रं पुरैवाकतिशौरिनेदम् इति प्रशंसन् किल गोपलोको भवन्मुखा लोकरसेऽन्यमाङ्क्षीत् दिने दिने तत्प्रतिवृद्धलक्ष्मीरक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादयि वासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपः समितः कथासङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् अहो कुमारो महिदत्तदृष्टिः स्मितं कृतं मां प्रति वत्सकेन एह्येहि मामित्युपसार्य पाणिं त्वयीश किं किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलं बधुलामलासीः निपाययन्ती स्तनमङ्गकं त्वां विलोकयन्ती वदनं हसन्तीं दशां यशोदा कथमान्न भेजे सतादृशः पाहि हरे गदान् मां श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्द चिन्मयने शरणं श्रीचोट्टानिक्कर भगवती अम्मये शरणं नारायण अखिल गुरो भगवन् नमस्ते।